ॐ दक्षिणान्मये घातविज्ञाय घातविज्ञपते दैवीयान सेव्यः पालु तीसुको प्रभाकर बिंद तीसुको ఇంకెవరైనా పాలు పెరుగున్నాయా? పాలు పెరుగున్నంటే ఇచ్చే స్వదే ఓం శాంతి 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 సహస్ర శీర్ష పురుష సహస్రాక్ష సహస్ర భాగ సభూమిం విషధోరుత్వా అత్యధిష్టం శాంగులం పురుష ఈవేదకం సర్వం యద్భూతం యత్సవ్యం ఉదామృతత్వస్యేషానః కథన్నేన్నాతిరోహతి ततो विष्पत्ते ग्रामतो शासनानशनीयवे तस्मात् विराजायतः विराजोदि पुरुषः सजातो अत्यरिक्षदः पश्चाद्वमी मधोपुरः यत्परशेन विषादेवायज्ञमदल्मदः वसन्तो अस्याद्धाज्यम् रेष्मिद्म शरदवेः सत्तास्यासनिवर्गः त्रिसप्तस्तविधकृतः देवायज्ञमन्वानः अवत्तम् वरषम् वशम् तमयज्ञम् ऋषिवृक्षेण वरषम् जातमग्रतः तेन देव अयन्दसाध्यारुषेष्टे छन्दागोषीकृतस्मात् यतस्तस्मात् अजायतः तस्मादस्त अजायन्तः एके चो वैधातः गावो हि मुखन्यमस्य उपाहो कावोरोपाधा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यकृतः ऊरु तदस्य दैष्यः पत्यागम् शूद्रोदायते वा सर्वशे प्रेक्ष्यते लक्ष्मीश्च वत्सौ आहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टम् मनिषाणा सर्वम् मनिषाणा अमम् मनिषाणा ॐ शान्ति शान्ति शान्तिः शुद्धोदकस्नानम् समर्पयामि स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यातवेषयम् शन्नास्तद्विपदे शञ्चतस्पदे ॐ शान्ति शान्ति शान्तिः पञ्चामृतस्नानम् समर्पया शीर्षः पुरुषः सहस्राक्षसहस्रभात् सभूमिम् विश्वतोरुत्वः अत्यधिष्ठदशाङ्गुलम् प्रशयेवेदकम् सर्वम् यद्भूतम् यत्सभव्यम् उतामृतस्येषानः हिरण्येन्नातिरोहति एतावानस्य महिमः अतोऽध्यायागोश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतन्दिभिः त्रिपादोऽस्ति पुरुषः पादोऽस्य हनुमात्मनः ततो विश्वस्य क्रामत् ओक मूर्तो प्रकाशितो Thank you.
ఒక్కసారి పుణ్యలేదు తాని తాని ప్రణశ్యంతే ప్రదక్షిణం బహుపదే అపోహం పాపకర్మాహం పాపాపవసంభవః స్వయమాంబుదయాది ఆశరణాగత వత్సరా అన్యదాశరణాస్తికమేవ శరణం నమః కస్మాత్ కారుణ్యవాదేన రక్ష రక్ష గోలక్ష్మి మహాలక్ష్మి బుట్టాయి దేవతాభ్యో నమః అందరు కూడానండి अंदर वो ब्राह्मण साधु संत क्षेमा